ओं वन्दे देवहुमापतिं सर्वगुरुं वन्दे जगत्कारणं वन्दे पन्नकभूषणं मृगधरं वन्दे पशूनां पतिः वन्दे सूर्यशशाङ्कवयनं वन्दे मुकुन्दं प्रियं वन्दे भक्तजनाश्रयं वरदं वन्दे शिवं शङ्करं ध्याये नित्यं महेशं रजतकिरणिभं चारुचन्द्रावतंसं रत्नाकलपोज्ज्वलाङ्गं परशुराभीत्यसम्प्रसन्नं पद्मासीनं समन्तासनं व्याकृतिवसानां विश्वादं विश्वबीजं निखिलवेणं पञ्चवक्रं त्रिनेत्रम् इति सङ्कल्पं कुर्यात्तः। नमः परमात्मनः प्राणपुरुषोत्तमाय अद्य ब्रह्मणे द्वितीयप्रार्थस्य श्वेतवाराकल्पे वैवस्वतमन्त्रे अष्टावसप्तमः कलियुगे कलिप्तं शनि जम्बूद्वीपे भारतखण्डे भारतवर्षे आर्यावृतान्तर्गतदेशे हिमवद्देशप्रदेशे सुमित्रकृपारस्विः अलकनन्दा मन्दाकिनी सोनगङ्गा समीपे बौद्धावतारे यज्ञनां पर्वताग्रे सुमेरु दक्षिणपार्श्वे स्थानलक्ष्मीनारायण क्षेत्रतीर्थत्रियोगी नारायणं सूर्य उत्तरायणः ग्रीष्मऋतुः शुक्लपक्षे शुक्लिः द्वादश्यां त्रयोदश्यां संयुक्तपुण्यतिथौ वासरान्तर्वाससंहितायां शुक्र शनिवासर संहितायाम् एतत्समये मध्याह्नकालसमये तीर्थत्रियोगी नारायणम् आद्य अमुक गोत्रोत्पन्नः अमुक नाम श्रवणः अमुक गोत्रोत्पन्नः धूलीपल्ला रविन्द्र बाबूजी कौणिल्य गोत्रोत्पन्नः एकः जोड़ी नाग नागिन भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। मेहा अग्रवाल अत्रि गोत्रोत्पन्नः मेहा अग्रवाल अत्रि गोत्रोत्पन्नः एक नाग नागिन भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। राहुल कुमार गुप्ता जी कश्यप गोत्रोत्पन्नः एक जोड़ी नाग नागिन भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। डिम्पल थमाणी जी रेवती नक्षत्रम एक जोड़ी नाग नागिन भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सुचित्रा मानकोस्कर वाल्मीकि गोत्रोत्पन्नः एक जोड़ी भगवान शंकर माता पार्वती अर्पणमस्तु। दिव्यांश जैन जी ओसवाल गोत्रोत्पन्नः एक जोड़ी भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। क्षिप्रा मोरेकर कश्यप गोत्रोत्पन्नः एक जोड़ी अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। इंद्रजीत राय जी मोदगोले गोत्रोत्पन्नः एक जोड़ी नाग नागिन भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सर्वेषां यजमानः सहकुटुम्बस्य सपरिवारस्य अखिल कुटुंब सहितम् आयु आरोग्य लाभार्थित्वे सकल मनोकामना सिद्ध्यर्थित्वे प्राप्त लक्ष्मी चिरकाल संरक्षण प्राप्तित्वे शास्त्री गंगा गोदान चरण पूजा श्रुति स्मृति प्राणोक्त फल प्राप्तित्वे राजकार्य सुवृद्धि ग्रह सुख शांतित्वे धर्म अर्थ काम मोक्ष शुभ लाभार्थित्वे श्री लक्ष्मीनारायण क्षेत्र तीर्थ त्रियोगी नारायणं भगवान शंकर माता पार्वती प्रसन्नार्थित्वे नाग नागिन यत् समर्पयामि भ्यो नमो नमः। मन्त्रार्था सफला सन्तु पूर्णा सन्तु मनोरथः शत्रूणां बुद्धिना सन्तु मित्राणां मुदश्च भः इति सङ्कल्पं पुनः कुर्यातः। अमुक नाम श्रवणः अमुक गोत्रोत्पन्नः नाम श्रवणः भरत कुमार जी कश्यप गोत्रोत्पन्नः एक रुद्राक्षः भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। बेलपत्रं भगवान शंकर माता पार्वती अर्पणमस्तु। त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिधायुधं त्रिजन्म पापसंहारं बेलपत्रं शिवार्पणम्। अनुविद खरे जी कश्यप गोत्रोत्पन्नः अन्वित खरे जी कश्यप गोत्रोत्पन्नः एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। मंत्रार्था सफला सन्तु बेलपत्रं त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिधायुधं त्रिजन्म पापसंहारं बेलपत्रं शिवार्पणम्। अन्नपूर्णा बर्बूरः कश्यप गोत्रोत्पन्नः एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च बेलपत्रं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। मेहा अग्रवाल जी अन्नपूर्णा बर्बूरा कश्यप गोत्रोत्पन्नः धतूरा एक है एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। बेलपत्रं त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिधायुधं त्रिजन्म पापसंहारं बेलपत्रं शिवार्पणमस्तु। ओम हरि ओम महामेहा अग्रवाल जी अत्रि गोत्रोत्पन्नः रुद्राक्ष 11 एकादश रुद्राक्ष भगवान शंकर माता भगवान शंकर अर्पणमस्तु। एकादश धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च 21 बेलपत्र 29 बेलपत्रं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। श्रावंती वीणः चंद्रावत गोत्रोत्पन्नः एकादश बेलपत्रं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। श्री हर्षाजी गौतम गोत्रोत्पन्नः एक रुद्राक्षः तथा च एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अरुण सिंह जी वत्स गोत्रोत्पन्नः एकादश बेलपत्रं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च किशन बड़ोदरियाः कश्यप गोत्रोत्पन्नः एकः रुद्राक्षः तथा च एको धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। परसों यार 20 नहीं हुआ दोस्त परसों पर कब पूछो यार। श्री हर्षाजी गौतम गोत्रोत्पन्नः एक और रुद्राक्ष एक और धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अरुण सिंह जी वत्स गोत्रोत्पन्नः एकादश बिलपत्रम अरुण सिंह जी एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। तथा छो किशन बड़ोदरिया जी कश्यप गोत्रोत्पन्नः एक और रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। एक और धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु। एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। विनोद सुधार जी चौहान गोत्रोत्पन्नः एकादश बिलपत्रम त्रिजलम त्रिगुणाकारं त्रिनेत्रं त्रिधायुधं त्रिजन्म पापसंहारं बिलपत्रं शिवार्पणं भगवते श्री साम्य शिवाय नमः। अंकित कुमार गुप्ता जी कश्यप गोत्रोत्पन्नः एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। वेंकट साई बारा प्रसाद वापंगी गौतमी जी नागेश्वर गोत्रोत्पन्नः एक रुद्राक्ष तथा चो एक धतूरा तथा चो एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। गणेश लक्षय मार्बल जी नागेश्वर गोत्रोत्पन्नः एक और रुद्राक्ष एक और धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु एकादश बेलपत्रम। डिम्पल थवाणी जी रेवती नक्षत्रम एक और रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु तथा चो एकादश बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। सपना जी सिरसाला गोत्रोत्पन्नः एक और धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अर्नबी बैंजी सांडिल्य गोत्रोत्पन्नः एक और रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तुकाराम नामदेव भोसले कश्यप गोत्रोत्पन्नः 5 धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 21 बेलपत्र हैं भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च तुकाराम नामदेव भोसले कश्यप गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरा तथा चो एकादश बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सार्मिक प्रमाणिक आलिमान गोत्रोत्पन्नः एकादश बेलपत्रम भगवान शंकर माता पार्वती एकादश बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। दिव्यांश जैन ओसवाल गोत्रोत्पन्नः एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु तथा चो 21 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा चो शिप्रा मारेकर कश्यप गोत्रोत्पन्नः एक और रुद्राक्ष एक और धतूरा एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। देविका लहरकर एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। प्रतिभा सुरेश जी सत्याऋषि गोत्रोत्पन्नः एक रुद्राक्ष तथा चो एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा चो प्रतिभा सुरेश जी सत्यऋषि गोत्रोत्पन्नः एक रुद्राक्ष एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। राया कृष्ण मैधुमल्ली परिल्ला गौतम चित्रा नक्षत्रम तुला राशि एक रुद्राक्ष एक धतूरा एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। इंद्रजीत राय जी मौद्र गोलो गोत्रोत्पन्नः एक रुद्राक्ष तथा चो एक धतूरा तथा चो एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तुषार रश्मि अहिर जी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष तथा चो एकादश बिलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। मंत्रार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां मुदिना सन्तु मित्राणां मुदयस्तवः। भगवते श्री साम्य शिवाय नमः। ओम हरि ओम जा खुलदुबा भी। ओम हरि ओम महामंगलम सर्वेशानां यजमानाः सह कुटुम्बस्य सपरिवारस्य अखिल कुटुंब सहितम आयु आरोग्य ऐश्वर्य सकल मनोकामना सिद्ध्यर्थत्वे प्राप्त लक्ष्मी चिरकाल संरक्षण अप्राप्त लक्ष्मी प्राप्तित्वे शास्त्री गंगा गोदान चरण पूजा क्रमांकत्वेन श्रुति स्मृति प्राणोक्त फल प्राप्तित्वे राजकार्य सुवृद्धि ग्रह सुख शांतित्वे धर्म अर्थ काम मोक्ष सुविजय लाभार्थत्वे भगवान शंकर माता पार्वती प्रीत्यर्थम। रुद्राक्षमालायां धतुरः तथा च बेलपत्रम् यत् समर्पयामि भ्यो नमो नमः इति संकल्पं पुनः कुर्यात्। नाम श्रवणः गोत्रोत्पन्नः भरतकुमारजी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। बेलपत्रम 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिदायुधं त्रिजन्म पापसंहारं बेलपत्रं शिवार्पणम्। अन्वित खरेजी कश्यप गोत्रोत्पन्नः अन्वित खरेजी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष तथा च 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। बेलपत्र पर हाथ उठाए। तथा च मेहया अग्रवाल जी अत्रि गोत्रोत्पन्नः 11 रुद्राक्ष तथा च 11 धतूरा तथा च 21 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। श्रावंती बीणाजी चंद्रावत गोत्रोत्पन्नः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। श्री हर्षाजी गौतम गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरः भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। अरुण सिंह जी वत्स गोत्रोत्पन्नः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। किशन बड़ोदरिया जी कश्यप गोत्रोत्पन्नः एक रुद्राक्षमाला एक रुद्राक्ष एक धतूरः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। विनोद सुधार जी चौहान गोत्रोत्पन्नः एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु तथा च बेलपत्रम 11 भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। अच्छा, अंकिता गुप्ता जी कश्यप गोत्रोत्पन्नः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। अजीत कुमार बीजी कश्यप गोत्रोत्पन्नः एक रुद्राक्षः एक धतूरः भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। भार्गव साहू जी अंबाजी गोत्रोत्पन्नः एक रुद्राक्ष एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। अजीत कुमार बीजी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु। भार्गव साहजी अंबाजी गोत्रोत्पन्नः एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। राहुल कुमार गुप्ता जी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरा एक बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। वेंकट साई बाला प्रसाद बपंगी गौतम जी नागेश्वर गोत्रोत्पन्नः एक रुद्राक्षः एक धतूरा व द्वारिदवरपर्णि जो एक धतूरः एक बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। गणेश लक्षय मार्वेल जी नागेश्वर गोत्रोत्पन्नः एक रुद्राक्षः एक धतूरः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। डिम्पल थवाणी रेवती नक्षत्रम एक रुद्राक्षः भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। मंत्रार्थ सबला संतु पूर्ण 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। सपना जी सिरसाला गोत्रोत्पन्नः एक धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। अर्नबी बेंजी सानिल्य गोत्रोत्पन्नः एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु। तुकाराम नामदेव भोंसले जी कश्यप गोत्रोत्पन्नः 5 धतूरा भगवान शंकर माता पार्वती अर्पणमस्तु तथा च 21 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। तुकाराम वतानि नामदेव भोंसले जी कश्यप गोत्रोत्पन्नः एक रुद्राक्षः एक धतूरः ते उतानि बेजु तथा च 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री स्वामी शिवाय नमः। सार्मिखा प्रमाणिक जी आलिमान गोत्रोत्पन्नः 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। दिव्यांश जैन जी ओसवाल गोत्रोत्पन्नः एक रुद्राक्ष भगवान शंकर माता पार्वती अर्पणमस्तु 21 बेलपत्रम तथा च सिप्रा मोरेकर जी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरा 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु तथा च देविका लहकर जी 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। प्रतिभा सुरेश जी शल्या ऋषि गोत्रोत्पन्नः एक रुद्राक्ष 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु तथा च राम्या कृष्ण मैथु कुल्ली परेला गौतम चित्रा नक्षत्रम तुला राशि एक दतूरा भगवान शंकर माता पार्वती अर्पणमस्तु 11 बेलपत्रम। इंद्रजीत राय जी मौदगोला गोत्रोत्पन्नः एक रुद्राक्ष एक धतूरा 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। तुषार रश्मि अहिर जी कश्यप गोत्रोत्पन्नः एक रुद्राक्ष 11 बेलपत्रम भगवान शंकर माता पार्वती अर्पणमस्तु। सर्वेषां यजमानस्य कुटुम्बस्य सपरिवारस्य अखिल कुटुंब सहितम् आयु आरोग्य सुरलाभार्थे सकल मनोकामना सिद्ध्यर्थत्वे प्राप्त लक्ष्मी चिरकाल संरक्षण प्राप्तित्वे शास्त्री गंगा गोदान क्षण पूजा क्रमांकत्वेन श्रुति स्मृति प्राणोक्त फल प्राप्तित्वे राजकार्य सुवृद्धि ग्रह सुख शांतित्वे धर्म अर्थ काम मोक्ष विजय लाभार्थत्वे महादेव पार्वती आस्थान मंडप मोती बजाई बेलपत्रम धतूरा तथा च रुद्राक्षमालायां भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अब बोल बा अमुक नाम श्रमणः अमुक गोत्रोत्पन्नः धूलिपल्ला रविंद्र बाबूजी, धूलिपल्ला रविंद्र बाबूजी कौनिल गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 100 ml गुलाब जल है। तथा च भरत कुमार जी कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल तथा च 10 ग्राम सही शहद मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु तथा च 250 ml Ganga जल नहीं होनी थोड़ा थोड़ा बस। तथा जो भरत कुमार जी कश्यप गोत्रोत्पन्न 100 ml गुलाब जल 10 ग्राम मधु तथा जो 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अन्वित खरे जी कश्यप गोत्रोत्पन्न 100 ml गुलाब जल तथा च 10 ग्राम शहद मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अन्नपूर्णा बरबोरा जी कश्यप गोत्रोत्पन्न 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु गंगा जल 250 ml भगवान शंकर माता पार्वती अर्पणमस्तु तथा च मेहा अग्रवाल अत्रि गोत्रोत्पन्न 50 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु गुलाब जल 250 ml 250 ml गुलाब जल तथा च 500 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु। गंगेश यमुनेश्च गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु पुष्पाध्यान तीर्थानि गंगा जलाश्रितः आगच्छन्तु स्नानार्थे पूजा कर्म समारभे। चंदावत जी 100 ml गुलाब जल 100 ml तथा च मधु 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु तथा च श्री हर्षा जी गौतम गोत्रोत्पन्न 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः तथा च गुरप्रीत कौर जी पासी गोत्रोत्पन्न 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु तथा च बिट्टू प्रसाद कश्यप गोत्रोत्पन्न 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। फ्रांसिस विक्टोरिया जी कश्यप गोत्रोत्पन्न 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः तथा च अभिनंदन सरकार जी भारद्वाज गोत्रोत्पन्न 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु तथा च 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु। किशन बड़ोदरिया जी कश्यप गोत्रोत्पन्न 100 ml गुलाब जल जी 100 ml गुलाब जल जी भगवान शंकर माता पार्वती अर्पण तथा च मधु स्नानं 10 ग्राम तथा च 250 ml Ganga जल। गंगेश यमुनेश शिव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु पुष्पाध्यान तीर्थानि गंगाध्याय श्रेष्ठः। सौम्या त्रिवेदी जी उपमन्यु गोत्रोत्पन्न 100 ml गुलाब जल 100 ml गुलाब जल जी तथा च 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अजीत कुमार बी जी कश्यप गोत्रोत्पन्न 250 ml Ganga जल 250 ml Ganga जल 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। किशन बड़ोदिया जी कश्यप गोत्रोत्पन्न 100 ml गुलाब जल 10 ग्राम मधु स्नानं 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सौम्या त्रिवेदी जी उपमन्यु गोत्रोत्पन्न 100 ml गुलाब जल तथा च मधु स्नानं 10 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु तथा च अजित कुमार बी जी कश्यप गोत्रोत्पन्न 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु तथा च भार्गव शाह जी अंबाजी गोत्रोत्पन्न 100 ml गुलाब जल तथा च 10 ग्राम मधु स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। राहुल कुमार गुप्ता जी कश्यप गोत्रोत्पन्न 100 ml गुलाब जल जी और तथा च 10 ग्राम मधु स्नानं तथा च 250 ml Ganga जल गुलाब जल तथा च पुनीत शर्मा जी वाल्मीकि गोत्रोत्पन्न 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। वेंकट साई बारा प्रसाद वपंगी गौतमी गणेश लक्ष्य मार्वेल नागेश्वर गोत्रोत्पन्न 100 ml गुलाब जल 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। डिम्पल थवाणी जी रेवती नक्षत्रम 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा छ उषा CM अक्षी। अक्षि मथुला गोत्रोत्पन्नः 10 ग्राम मधुस्नानं 10 ग्राम मधुस्नानं खूब नमो वा 10 ग्राम मधुस्नानं भगवान शंकर माता पार्वती अर्पण भगवती श्री साव्य शिवाय नमः। सुचित्रा मानकोस्कर सुचित्रा मानकोस्कर जी वाल्मीकि गोत्रोत्पन्नः 250 ml गंगाजल 250 ml गंगाजल तथा च जय लक्ष्मी प्रिया शिव गोत्रोत्पन्नः 100 ग्राम मधु 100 ग्राम मधु स्नानं ते समर्पयामि भ्यो नमो नमः भगवते श्री साम्य शिवाय नमः। 100 ग्राम जी। तथा च तुकाराम नामदेव भोसले कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 50 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च तुकाराम नामदेव भोसले कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। दुबे कुमार जी कश्यप गोत्रोत्पन्नः 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सुनंदा जी कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च शर्मिष्ठा प्रमाणिक जी आलिमान गोत्रोत्पन्नः 100 ml गुलाब जल 250 ml Ganga जल भगवान शंकर माता पार्वती अर्पणमस्तु। दिव्यांश जैन जी ओसवाल गोत्रोत्पन्नः 100 ml गुलाब जल 10 ग्राम मधु स्नानं 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। शिप्रा मोरेकर जी कश्यप गोत्रोत्पन्नः 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। देविका लहकर 100 ml गुलाब जल 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। देविका लहकर जी 100 ml गुलाब जल 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च मधु स्नानं 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। प्रतिभा सुरेश जी शल्या ऋषि गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। मधु स्नानं 10 ग्राम मधु स्नानं 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च पिंकी सिद्धिदाता पांडे जी स्वर्णवत्स गोत्र ब्राह्मण मधु स्नानं 10 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु। सौम्यकांता लंका कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। स्वास्तिका सिंह जी कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल स्वास्तिका सिंह जी कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। अंकिताब तिवारी जी कश्यप गोत्रोत्पन्नः 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च विपिन कुमार त्रिपाठी जी सानिल गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। इंद्रजीत राय जी गोदगोला गोत्रोत्पन्नः 100 ml गुलाब जल भगवान शंकर माता पार्वती अर्पणमस्तु। तुषार रश्मि अहिर जी कश्यप गोत्रोत्पन्नः 100 ml गुलाब जल तथा च 10 ग्राम मधु स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। सर्वेषां यजमानः सह कुटुंब जरा बेबी लगो पर सर्वेषां यजमानः सह कुटुंब थोड़ा और यो पीडिया पे कुछ सर्वेषां यो पढ़नी आसो दुई दो सर्वेषां यजमानः सह कुटुंब सह परिवारस्य अखिल कुटुंब सहितम आयु आरोग्य सुलाभार्थित्वे सकल मनोकामना सिद्ध्यर्थत्वे प्राप्त लक्ष्मी चिरकाल प्राप्तित्वे शास्त्री गंगा गोदान चरण पूजा क्रमांकत्वेन श्रुति स्मृति प्राणोक्त फल प्राप्तित्वे राजकार्य सुवृद्धि ग्रह सुख शांतित्वे धर्म अर्थ काम मोक्ष सुभी लाभार्थित्वे यो स्थान श्री लक्ष्मीनारायण क्षेत्र श्री तीर्थ त्रियुगी नारायणम भगवान शंकर माता पार्वती प्रसन्नार्थित्वे गुलाब जल गंगा जल तथा च मधु स्नानं दुग्ध दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। मंत्रार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां बुद्धिना सन्तु मित्राणां मुदयस्तव भगवते श्री साम्य शिवाय नमः। ओम हरि ओम तत्सत् हरि हरि विष्णु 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 राज्ञो श्रीमद् भगवत महापुरुषस्य अद्यो श्री ब्रह्मणे द्वितीय प्रार्थे श्वेत बाराकल्पे वैवस्वतमन्त्रे अष्टावसप्तमे कलियुगे कलिप्तमिषणे जम्बूद्वीपे भारतखंडे भारतवर्षे आर्यावर्तान्तर्गत देशे हिमवत देश प्रदेशे सुमेध कृपारस्वै स्थान लक्ष्मीनारायण क्षेत्र तीर्थ त्रियुगी नारायणम सूर्य उत्तरायणे ग्रीष्म ऋतुः ज्येष्ठ मासे शुक्लपक्षे शुक्ली ज्येष्ठ मासे शुभे शुक्लपक्षे शुक्ली द्वादश्यां त्रयोदश्यां शुक्लवासरान्तवासंहितायां शुक्रवासर संहितायां शुक्र शनिवासर संहितायाम् एतत् समय। एतत् समय मध्याह्नकालसमये तीर्थयोगी नारायणम् अद्य नाम शर्मणः अमुक गोत्रोत्पन्नः धूलिपल्ला रविंद्र बाबूजी कौंडिल्य गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च सौरभ कुमार मिश्रा जी भारद्वाज गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च भरत कुमार जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। 100 ग्राम घृत स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। 250 हाँ यहाँ से ले लो, गणेश जी द्वार पे 100 ग्राम घृत स्नानम तथा चो दधि स्नानम 250 ग्राम 250 ग्राम दधि स्नानम ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा चो अन्वित खरे जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानम 100 ग्राम घृत स्नानम 250 ग्राम दधि स्नानम ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। कश्यप अन्नपूर्णा बरबोरा जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानम 250 ml भगवान शंकर माता पार्वती अर्पणमस्तु। घृत स्नानम 100 ग्राम घृत स्नानम 100 ग्राम घृत स्नानम ते भगवान शंकर माता पार्वती अर्पणमस्तु। 250 ग्राम दधि स्नानम ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च मेह अग्रवाल जी अत्रि गोत्रोत्पन्नः 500 ग्राम दधि स्नानम तथा च दुग्ध स्नानम 500 ml तथा च 250 ग्राम घृत स्नानं ते भगवान 250 ग्राम घृत स्नानं ते समर्पयामि। भ्योत्रोभ्यो नमो नमः। श्री हर्षाजी गौतम गोत्रोत्पन्नः 100 ग्राम घृत स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। दधि स्नानं 250 ग्राम 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। छाया सिन्हा जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अभिनंदन सरकार जी भारद्वाज गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अभिनंदन सरकार जी भारद्वाज गोत्रोत्पन्नः 250 ml दुग्ध स्नानं दधि स्नानं 250 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। किशन बडोदरिया जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं 100 ग्राम घृत स्नानं 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च विनोद सुथार जी चौहान गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अंकिता गुप्ता जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सौम्या त्रिवेदी जी उपमन्यु गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। अजीत कुमार बी जी कश्यप गोत्रोत्पन्नः 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। भार्गव शाहजी अंबाजी गोत्रोत्पन्नः 100 ग्राम घृत स्नानं तथा च दधि स्नानं 250 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। राहुल गुप्ता जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। घृत स्नानं 100 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु। दधि स्नानं 250 ग्राम भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च वेंकट साई बारा प्रसाद बपंगी गौतमी गणेश लक्षय मार्वेल जी नागेश्वर गोत्रोत्पन्नः 250 ml दुग्ध स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु। घृत स्नानं 100 ग्राम 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। सुचित्रा मानकोस्कर वाल्मीकि गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। तथा च तुकाराम नामदेव भोसले जी कश्यप गोत्रोत्पन्नः 100 ग्राम घृत स्नानं है 100 ग्राम तथा च 250 ml ग्राम दधि स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु। 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च तुकाराम नामदेव भोसले कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं 100 ग्राम घृत स्नानं 250 ग्राम दधि स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु भगवते श्री साम्य शिवाय नमः। विवेक कुमार जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। हाँ, नहीं एक और है कुछ। तथा च देव्यांश जैन जी ओसवाल गोत्रोत्पन्नः 250 ग्राम दधि स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। चलवा क्षिप्रा मोरेकर जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। 100 ग्राम घृत स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। 500 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। देविका लहकर जी 250 ml दुग्ध स्नानं 250 ml थोड़ा जब 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। प्रतिभा सुरेश जी शल्या ऋषि गोत्रोत्पन्नः 250 ml दुग्ध स्नानं तथा च 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। पिंकी सिद्धिदाता पांडे जी स्वर्णवत्स गोत्रोत्पन्नः स्वर्णवत्स गोत्र ब्राह्मण उत्पन्नः 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। सौम्यकांत लंका जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च स्वास्तिका सिंह जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता दूध वा 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। स्वास्तिका सिंह जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। अंकिता तिवारी जी कश्यप गोत्रोत्पन्नः 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। विपिन कुमार त्रिपाठी जी शांडिल्य गोत्रोत्पन्नः 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च रम्या कृष्ण मैथुकु मल्ली परिल्ला गोत्रम चित्रा नक्षत्रम तुला राशि 250 ml दुग्ध स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। तथा च इंद्रजीत राय जी मौदगोला गोत्रोत्पन्नः 250 ml दुग्ध स्नानं 100 ग्राम घृत स्नानं 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। धोल तखुंडाने करवा 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। शिवाय नमः। तथा च इंद्रजीत राय जी मौदगोला गोत्रोत्पन्न 250 ml दुग्ध स्नानं 100 ग्राम घृत स्नानं 250 ग्राम दधि स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। तुषार रश्मि अहिर जी कश्यप गोत्रोत्पन्नः 250 ml दुग्ध स्नानं 250 ग्राम दधि स्नानं भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। सर्वे स्थानां यजमानः सह कुटुंब शोष परिवारस्य अखिल कुटुंब सहितम आयु आरोग्य सुलाभार्थित्वे सकल मनोकामना सिद्ध्यर्थत्वे प्राप्त लक्ष्मी चिरकाल संरक्षण अप्राप्त लक्ष्मी प्राप्तित्वे शास्त्री गंगा गोदान चरण पूजा श्रुति स्मृति प्राणोक्त प्राप्तित्वे राजकार्य सुबुद्धि ग्रह सुख शांतित्वे धर्म अर्थ काम मोक्ष सुविजय लाभार्थित्वे महादेव पार्वती स्थान मोदी बजाय चावल दान अन्नदान फलदान वस्त्रदान भूषणदान कमांगत्वे नमः। दुग्ध स्नानं दधि स्नानं घृत स्नानं ते भगवान शंकर माता पार्वती अर्पणमस्तु। भगवते श्री साम्य शिवाय नमः। मंत्रार्थ सफला सन्तु पूर्णा सन्तु मनोरथः शत्रूणां बुधिना सन्तु मित्राणां मुदयस्तव मंगलं भगवान विष्णु मंगलं गणपतिः मंगलं पुंडरीकाक्ष मंगलाय स्तनोहरि। लघुबल ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मह उर्वारुकमिव वन्दनात् मृत्युर्मोक्षीयमामृतातः चन्दनं च महत्त्वपूर्णं महापवित्रम् आपदा हरते नित्यं तिष्ठति लक्ष्मी सर्वदा। ओम नागेन्द्राय त्रिलोचनाय भस्मांगराय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मह उर्वारुकमिव वन्दनात् मृत्युर्मोक्षीयमामृतात् भद्रं करोमि भद्रं कर्णवे शृणुयाम देवां भद्रं पश्चिमाजभिजनां स्थिरैरङ्गे तुष्टुभागुं सस्तनविरसें मयि देवहितं यदायु मंगलं भगवान् विष्णु मंगलं गरुडध्वजो मंगलं पुंडरीकाक्षं मंगलाय स्तनोहरि। चन्दनं च महत्त्वपूर्णं महापवित्रम् आपदाहर्ते नित्यं तिष्ठति लक्ष्मी सर्वदा। ते जरा गोल्यो सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषाम् इन्द्रश्यामोदयस्तो जनार्दनं यत्र योगेश्वरं कृष्णो यत्र पार्थो धर्मम्। ओम हरि ओम महागायत्री हरिष्टुपङ्क्त्याशाः प्रतिध्वनिका कुप्सूचिभिः समयन्तत्वः सहस्तोमाः सचन्दास आपतास ब्राह्मारिकयोस्पतदेभ्यः पूर्वेखां पन्तः मनुदृशधीरान् वालेभिरेण जागृतो धूर्मुदयति देवन्तु तत्सप्तस्याः तथैव बैठ बैठो तदुसप्तस्याः तथैव इति दुरङ्गमनज्योतिखां रेखन्तं मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यापसोमनिगणो जगेन गणवन्दनाखुधीराः जगपूर्वं यक्ष्मन्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ओम हरि ओम मह नमामीशमीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोङ्कारमूलं तुरीयं गिराख्यानगौतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागार संसारपारं नतोऽहं तुषाराद्रिसङ्कास गौरं गम्भीरं मनोभूतकोटि प्रभूषिशरीरं स्फुटमौलिकल्लोलिनिचारुगङ्गालसन्ध्याबालबालेन्दुकण्ठे भुजङ्ग चलत्कुण्डलं भ्रूशुनेत्रं विशालं प्रसन्नानमनीलकण्ठं दयालं। मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथ भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजयम् अजम्यं भानुकोटिप्रकाशं त्रयं शूलनिर्मूलं शूलपाणि भजेऽहं। भवानीपतिभोगम्यं कलाधृतकल्याणकल्पान्तकारी सदा सच्चिदानन्ददाता पुरारिः चिदानंद संदोहमहोपकारी प्रसीद प्रसीद मम तथारी। न यावदुमानात् पादारविन्दं भजन्ति ये लोके परे वनानां न तावत् सुखं शान्ति सम्पन्नवासं प्रसीद प्रभो सर्वभूतादिवासं। न जानामि योगं जपं न पूजां न तोहं सदा सर्वदा शम्भुतुभ्यं जरा जन्म दुःखोदतापत्यमानं प्रभुपायि आपन्नमीशं शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रणे हरदोषये ये पठन्ति नरा भक्त्यः तेष शम्भो प्रसीदति। भगवते श्री साम्य शिवाय नमः। बोलो शंकर भगवान की जय। नमः पार्वती पते। हर हर महादेव। आज दिनांक 9 मई 2025 को देवधाम के माध्यम से जिन भी भक्तों ने यहाँ पे भगवान शंकर माता पार्वती जी को प्रसन्न करने के लिए रुद्राक्ष धतूरा दुग्ध दधि तथा नाग नागिन भगवान शंकर माता पार्वती को अर्पण किया है, मैं भगवान से प्रार्थना करता हूँ कि इनकी मनोकामना पूर्ण, घर में कुटुंब परिवार की रक्षा भगवान त्रिजुगीनारायण जी करें। जय वृद्धि कल्याण। सत संवत्सरम दीर्घमायु। जय हो। सत संवत्सरम दीर्घमायु। आवाहनं मे जानामि तवार्जनं पूजां च जानामि क्षम्यतां परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुख संपदा पूर्ण्यहं दर्शनार्थं मन्त्रार्थाः सफला सन्तु पूर्णा सन्तु मनोरथः शत्रूणां बुधिना सन्तु मित्राणां मुदयस्तव। बोलो लक्ष्मीनारायण भगवान की जय। बोलो त्रिजुगीनारायण भगवान की जय। बोलो सनातन धर्म की जय। भगवान मंगलम तनोहरि। यही स्थान जहाँ पे भगवान शंकर माता पार्वती का शादी हुआ है, ये विवाह का मंडप है। तीर्थ का मुख्य पूजा यहीं पे किया जाता है। अनेक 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 भक्त जो हैं यहाँ पे भगवान शंकर माता पार्वती जी की आराधना कर रहे हैं। तीर्थ पुरोहित यहाँ पे यहाँ पे पूजा करवा रहे हैं। यहाँ के तीर्थ पुरोहित हैं और तीर्थ की पूजा करवा रहे हैं। धर्मशाला नामक स्थान है। यह गायदान का किला है। यहाँ पे गोदान किया जाता है। ये पंडित जी यहाँ पे सुफल प्रसादी अपने जजमानों को देते हुए और ये हमारे पंडित जी यहाँ पे आते हुए, मैं भगवान त्रिजुगीनारायण जी से प्रार्थना करता हूँ कि इनकी सबकी जो है मनोकामना पूर्ण करे, विश्व का कल्याण हो, प्राणियों में सद्भावना हो। जय हो। सत संवत्सरम दीर्घमायु। सभी श्रद्धालु आते हुए वर्तमान में चार धाम यात्रा 2025 अभी चली हुई है, तो इस कारण काफ़ी भीड़ जो है यहाँ पे देखी जा रही है। हमारे तीर्थ पुरोहित यहाँ पे ये विष्णुकुंड है, विष्णुकुंड के पुजारी यहाँ पे धर्मराज जी हैं। धर्मराज जी के पुजारी श्री पंडित जी यहाँ पे हैं। आचमन चरणामृत देते हैं और टीका लगाते हैं इत्यादि करते हैं। तो मैं भगवान से प्रार्थना करता हूँ। ये रुद्रकुंड है। कहा जाता है जब भगवान शंकर माता पार्वती का यहाँ पे शादी हुआ था तो भगवान शंकर जी ने जो है रुद्रकुंड में स्नान किया था। ये सभी श्रद्धालु लोग यहाँ पे आते हुए आ रखे हैं और ये ब्रह्मकुंड है। यहाँ पे भी यात्री लोग जो हैं कि पंच स्नानी लेते हैं। स्नान का कुंड है। जो लोग स्नान नहीं करते छींटा लेते हैं। ये हमारे पंडित जी हैं। तो जय श्री त्रिजुगीनारायण जी की ये पूजा इत्यादि यहाँ पे करवाते हैं। ये भी हमारे पुरोहित जी हैं, यहाँ पे पूजा इत्यादि यहाँ पे करवाते हैं। ठीक है, हाँ, अभिषेक वगैरह करवाते हैं। ये भगवान का विष्णु श्री चक्र है। ये यज्ञ कुंड है। यहाँ पे भी तीर्थ कम के पूजा यहाँ पे किया जाता है। जब अन्य जगहों में भीड़ हो जाता है तो यहाँ पे पूजा की जाती है। माला इत्यादि का कार्यक्रम भी यहाँ पे होता है। अनेक अनेक प्रकार के भक्त यहाँ पे आए हुए हैं। ये अर्धनारीश्वर जी में पूजा हो रही है अभी और ये जौ तिल वाले हैं यहाँ पे। अब अंदर अखंड अग्नि में जो है जौ तिल यहाँ पे यहाँ से जाते हैं, फिर जौ तिल दिए जाते हैं। क्या नाम है पंडित जी आपका? सोहन प्रसाद। क्या करते हैं? जौ तिल दे रहे हैं आजकल। ये भगवान हाँ, अखंड अग्नि में हाँ, आहुति देने की जो संविदा है तो यहाँ से जाती है। ठीक है, ये गणपति महाराज जी हैं, मुख्य द्वार पे दाईं तरफ हैं और भगवान गणेश जी के दर्शन करने के पश्चात श्रद्धालु जो हैं अंदर गर्भगृह में प्रवेश करते हैं। ये मच्छिंद्र नाथ जी हैं, यहाँ के इष्ट दिक्पाल रक्षक हैं। ये ईशानेश्वर महाराज जी हैं। ये माता अन्नपूर्णा जी यहाँ पे हैं। अन्न धन की देवी नित्यानंद करी भराभय करी सौंदर्य रत्ना करी निर्धूता अखिल घोर पावन करी प्रत्यक्षम माहेश्वरी प्रालय याचल वंश पावन करी काशीपुराधीश्वरी भिक्षाम देहि कृपावलंबन करी माता अन्नपूर्णेश्वरी। ये अन्नपूर्णा जी के पुजारी हैं, तो इनसे जानेंगे कि ये अन्नपूर्णा माता जी का क्या यहाँ पे महात्म्य है, क्या इनका इतिहास है, किस प्रकार का ये यहाँ पे भक्तों को अपना आशीर्वाद देते हैं। आज अन्नपूर्णा माता का दर्शन करो। अन्नपूर्णा सदा पूर्णा शंकरो प्राण वल्लभे ज्ञान वैराग्य सिद्धार्थम भिक्षाम देहि चा पार्वती। यही जो है अन्न धन देने वाली माता है। तो सभी भक्तों से, सभी भक्तों की मनोकामना माता अन्नपूर्णा जी पूर्ण करे, कुटुंब परिवार की रक्षा करे, अन्न धन के भंडार सदैव भरे रहें। ये यहाँ पे पूजा की जा रही है भगवान अर्धनारीश्वर जी की, अर्धनारीश्वर मंदिर में। ये हमारे पंडित जी हैं, तीर्थ की पूजा इत्यादि करवा रहे हैं। ये बजरंगबली जी का मंदिर। जय हनुमान ज्ञान गुण सागर, जय कपीस लोक उजागर, रामदूत अतुलित धामा, अंजनी पुत्र पवन सुत नामा। और यहाँ पे ये शादी इत्यादि का यहाँ पे कार्यक्रम होता है। तो भगवान शंकर माता पार्वती का यहाँ पे शादी हुआ था, तो यहाँ पे शादी अभी किया जा रहा है। और शादी यहाँ पे नित्य शादियाँ भी होती रहती हैं। एक एक दिन में कम से कम 20-20, 25-25, 30-30, 40-40 शादियाँ होती हैं। ये शादी के जोड़े यहाँ पे बैठे हुए हैं, तो यहाँ पे शादी इत्यादि का कार्यक्रम भी चल ही रहा है। मैं भगवान त्रिजुगीनारायण जी से प्रार्थना करता हूँ कि भगवान सभी भक्तों की मनोकामना पूर्ण करे और जय प्रति कल्याण सदसम। और ये हमारे पंडित जी अपना झोला झंडा लेकर के यहाँ पे पहुँच चुके हैं। काफ़ी भीड़ मंदिर में है, बड़ी मुश्किल से पूजा हुई है। और ये भगवान के मुख्य दर्शन देखिए, अभी मौसम ठीक है तो भगवान के मुख्य शिखर के दर्शन हैं। और भगवान से प्रार्थना करते हैं कि यात्रा सफल मनोकामना।